भक्तामर प्रणत मौलिमणि प्रभाणामुद्योतकं दलित पापतमो वितानं सम्यक् प्रणम्य जिन पादयुगं युगादावालम्बनं भवजले पततां जनानां यः संस्तुतः सकलवाङ्मय तत्त्वबोधादुद्भूत बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तुष्ये किलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्र पोहं बालं विहाय जलसंस्थितमिन्दुबिम्बमन्यः कैच्छति जनः सहसा ग्रहीतुम् वक्तुं गुणान् गुणसमुद्र ससाङ्क कान्तान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकाल पवनोद्धत नक्रचक्रं को वातरीतुमलमम्बुनिधिं भुजाभ्यां सोऽहं तथापि तव भक्तिवशान् मुनीस कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभ्येति किं निजशिशोः परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहास्य धाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत्कोकिलः किल मधौ मधुरं विरौति तच्चारुचाम्रकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणात् क्षयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमासु सूर्यां सुभिन्नमिव सार्वरमन्धकारं मत्वेति नाथ तव संस्तवनं मयेदमारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननोदबिन्दुः आस्तां तवस्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जि नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वापयः शशिकरद्युतिदुग्धसिन्धोः क्षारं जलं जलनिधेरसितुं कैश्चित् यहि शान्तरागरुचिभिः परमाणुभिस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं क्व ते सुरनरोरगनेत्रहारी निःशेषनिर्जित जगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलासकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलापशुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टं चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिता चलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिता चलानां दीपोपरस्त्वमसिनाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहु गम्यः स्पष्टीकरोषि सहसायुगपज्जगन्ति नाम्भोधरोदर निरुद्ध महाप्रभावः सूर्यातिसायि महिमा सिमुनिन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बं किं सर्वरीषु शशिनान्निविवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ
निष्पन्नशाली वनशालिनी जीवलोके कार्यं कियज्जलधरैर्जलभारनं रहि ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिसुनायकेषु तेजःस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काच सकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयितोऽस्मेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान्नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो दधति भानि सहस्ररश्मिं प्राच्येव दिग्जनयति स्फुरदंशुजालम् त्वामामनन्ति मुनयः परमं पुमांसमादित्यवर्णममलं तमसः परस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगेश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं सङ्करोऽसि भुवनत्रय शङ्करत्वात् दातासि धीर शिवमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ति भुवनार्तिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्ति जगतः परमेश्वराय तुभ्यं नमो जिनभवो दधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संसृतो निरवकाशतया मुनीश दोषैरुपात्त विविधाश्रयजात गर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैरशोकतरुसंसृतमुन्मयूखमाभातिरूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमोवितानं बिम्बं रविरिव पयोधरपार्श्ववर्ति सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातं बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयाद्रिशिरसीव सहस्ररश्मेः कुन्दावदात जलचामरचारुशोभं विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छ शङ्खशुचिनिर्झरवारिधारमुच्चैस्तटं सुरगिरेरिव शातकुम्भं छत्रत्रयं तव विभाति शशाङ्ककान्तमुच्चैस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रिजगतः परमेश्वरत्वं गम्भीरतारवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी मन्दार सुन्दर न मेरु सुपारिजात सन्तानकातिकुसुमोत्कर वृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्या दिवः पतति ते वचसां ततिर्वा शुम्भत्प्रभावलय भूरि विभावि भोस्ते लोकत्रये द्युतिमतां द्युतिमक्षिपन्ति प्रोद्यद्दिवाकर निरन्तर भूरि सङ्ख्या दीप्त्या जयत्यतिनिशामपि सोम सौम्यां स्वर्गापवर्गगममार्गविमार्गनिष्टः सद्धर्मतत्त्वकथनैकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषास्वभावपरिणामगुणैः प्रयोज्यः उन्निद्रहेमनवपङ्कजपुञ्जकान्तिपर्युल्लसन्नखमयूखशिखार्भिरामौ पादौ पदानि तव यत्र जिनेन्द्रधत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुज्जिनेन्द्रधर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृतः प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकाशिनोऽपि स्च्योतन्मदाविलविलोलकपोलमूलमत्तभ्रमद्भ्रमरनादविवृद्धकोपम्
ऐरावताभमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्ने भकुम्भगलदुज्ज्वलशोणिताक्तमुक्ताफलप्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते कल्पान्त्यकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिघत्सुमिव सम्मुखमापतन्तं तन्नामकीर्तनजलं शमयत्यशेषम् रक्तिक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तसङ्कस्त्वन्नामनागदमनीहृदयस्य पुंसः वल्गत्तुरङ्गगजगर्जितभीमनादमाजौ बलं बलवतामपि भूपतीनाम् उद्यद्दिवाकरमयूखशिखापविद्धं त्वत्कीर्तनात् तमैवासुभिदामुपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुरयोधभीमे युद्धे जयं विजितदुर्जय जेयपक्षः त्वत्पादपङ्कजवनाश्रयिणो लभन्ते अम्भोनिधौ क्षुभितभीषणनक्रचक्रपाठीनपीठभयदोल्लणवाडवाग्नौ रङ्गत्तरङ्गशिखरस्थितयान् पात्रास्त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोदरभारभुग्नः शोच्यां दशामुपगताश्च्युतजीविताशः त्वत्पादपङ्कजरजोमृतदिग्धदेहामर्त्या भवन्ति मकरध्वजतुल्यरूपः आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गागाढं बृहन्निगडकोटिनिघृष्टजङ्घः त्वन्नाम मन्त्रमनिशं मनुजः स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति मत्तद्विपेन्द्रमृगराजदवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थम् तस्याशु नाशमुपयाति भयं भियेव यस्तावकं स्तवमिमं मतिमानधीते स्तोत्रस्रजं तव जिनेन्द्रगुणैर्निबद्धं भक्त्या मया रुचिर्वर्णविचित्रपुष्पं दत्ते जनो य इह कण्ठगतामजस्रं तं मानतुङ्गमवशाशमुपैति लक्ष्मीः।